पंचदशोऽध्याय पुरुषोत्तम योग श्री भगवान वाच ऊर्ध्वमूलमधःशाखं मशस्तं प्राहुर्व्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वा प्रसृत्य सशाखा गुणं प्रबुद्धा विषया प्रमाणा अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके नारूपमस्येह तथोपलभ्यते नन्दो न चर्जीन च सम्प्रतिष्ठा अशस्तमेनं सुविरूढमूलम् मसङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्जितव्यम् यस्मिन् गता न निवर्तन्ते भूयम् त्वमेव चाद्यं पुरुषं प्रपद्ये यथा प्रभूति प्रशस्ता पुराणी निर्माणमोहाजितसङ्गदोषा आध्यात्मनित्या विनिवृत्तकामां द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गे गच्छन्तमूढा पदमभयं तत् नन्तद्भासायते सूर्यो न शशाङ्क न पावकः यद्गत्वा न निवर्तन्ते तथामं परमं मम ममेवांशो जीवलोके जीवभूत सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्च पुत्रमतीश्वरः गृहीतैतानि संयाति वायुर्गन्धानि वासयात् श्रोतं चक्षुस्पर्शनं च रसनं घ्राण एव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामस्तन्तितव्यापि भुञ्जनं वा गुणानित्यं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैव पश्यन्त्यात्मनवस्थितं यतन्तो प्रकृतात्मानो नैन्यपश्यन्ति